ओम श्री गुरुभ्यो नमः। हरि ओम। अथ अथर्ववेदस्य कृषि सूक्तम्। श्रीरायुञ्जन्ति कवयो युगावितन्वते पृथक् धीरा देवेषु सम्नयो युनक्तशीरावियुगातानो दुःकृते यो नो वपते अबीजम् विराजस्नुष्टिः सवारा असन्नो नेदी यैत शृण्यः पक्वमायावन् लाङ्गालं पवीरवत्सुषेमं सोमसत्सारु उदिदिवावतु गामभिं प्रस्थावत् रथवाहनं पीवारेण च प्रभर्यम् इन्द्रः सीतानि गृह्णातु तां पूषा विरक्ष्यतु सा नः पयस्वती दुहामुत्तरा।